अष्टचत्वारिंशः सर्गः इन्द्रजिदभियोगः। ततस्तु रक्षोऽधिपतिर्महात्मा हनुमताक्षे निहते कुमारे मनः समाधाय तदेन्द्रकल्पम् समाधिदेशेन्द्रजितम् सरोषात्। तमस्त्रविच्छस्त्रविदाम् वरिष्ठः सुरासुराणामपि शोकदाता सुरेषु सेन्द्रेषु च दृष्टकर्मा पितामहाराधनसञ्चितास्त्रः। तवास्त्रबलमासाद्य नासुरानमरुद्गणाः न शेकुः समरे स्थातुम् सुरेश्वरसमाश्रिताः। न कश्चित् त्रिषु लोकेषु संयुगेन गतश्रमः भुजवीर्याभिगुप्तश्च तपसा चाभिरक्षितः। देशकालविभागज्ञः त्वमेव मतिसत्तमः न तेऽस्त्य शक्यम् समरेषु कर्मणा न तेऽस्त्य कार्यम् मतिपूर्वमन्त्रणे न सोऽस्ति कश्चित् त्रिषु संग्रहेषु वै न वेदयस्तेऽस्त्रबलम् बलम् च ते ममानुरूपम् तपसो बलम् च ते पराक्रमश्चास्त्रबलम् च संयुगे न त्वाम् समासाद्य रणावमर्दे मनश्रमम् गच्छति निश्चितार्थम्। निहताः किङ्कराः सर्वे जम्बुमाली च राक्षसः अमात्यपुत्रा वीराश्च पञ्चसेनाग्रयायिनः बलानि सुसमृद्धानि शाश्वनागरथानि च सहोदरस्ते दयितः कुमारोक्षश्च सूदितः न हि तेष्वेव मे सारो यस्त्वय्यरि निषूदना। इदं हि दृष्ट्वा मतिमन्महद्बलम् कपे प्रभावम् च पराक्रमम् च त्वमात्मनश्चापि समीक्ष्य सारम् पुरुष्ववेगम् स्वबलानुरूपम् बलावमर्दस्त्वयि सन्निकृष्टे यथा गते शाम्यति शान्तशत्रौ तथा समीक्ष्यात्मबलम् परम् च समारभस्वास्त्रविदाम् वरिष्ठ। न वीरसेना गणशोच्यवन्ती न वज्रमादाय विशालसारम् न मारुतस्यास्य गतिप्रमाणम् न चाग्निकल्पकरणेन हन्तुम्। तमेवमर्थम् प्रसमीक्ष्य सम्यक् स्वकर्म साम्याद्धि समाहितात्मा स्मरंश्च दिव्यम् धनुषोऽस्त्रवीर्यम् प्रजाक्षतम् कर्म समारभस्व। न खल्विदम् मतिश्रेष्ठा यत्त्वाम् सम्प्रेषयाम्यहम् इयम् च राजधर्माणाम् क्षत्रस्य च मतिर्मता नानाशस्त्रैश्च संग्रामे वैशारद्यमरिन्दमा अवश्यमेव बोद्धव्यम् काम्यश्च विजयो रणे। ततः पितुस्तद्वचनम् निशम्य प्रदक्षिणम् दक्षसुतप्रभावः चकार भर्तार महीनसत्त्वो रणाय वीरप्रतिपन्नबुद्धिः। ततस्तैः स्वगणैरिष्टैः इन्द्रजित् प्रतिपूजितः युद्धोद्धतकृतोत्साहः सङ्ग्रामम् प्रत्यपद्यत। श्रीमान् पद्मपलासाक्षो राक्षसाधिपते सुतः निर्जगाम महातेजाः समुद्र इव पर्वसु। सपक्षिराजा निलतुल्यवेगैः व्यालैश्चतुर्भिः सिततीक्ष्णदंष्ट्रैः रथम् समायुक्तमसङ्गवेगम् समारुरोहेन्द्रजिदिन्द्रकल्पः। सरथी धन्विनाम् श्रेष्ठः शस्त्रज्ञोऽस्त्रविदाम् वरः रथेनाभिययौ क्षिप्रम् हनूमान् यत्र सोऽभवत्। स तस्य रथनिर्घोषम् ज्यास्वनम् कार्मुकस्य च निशम्य हरिवीरोऽसौ सम्प्रहृष्टतरोऽभवत्। सुमहच्छापमादाय शितशल्यांश्च सायकान् हनुमन्तमभिप्रेत्य जगामरणपण्डितः।
तस्मिंस्ततः संयति जातहर्षे रणाय निर्गच्छति बाणपाणौ दिशश्च सर्वाः कलुषा बभूवुः मृगाश्च रौद्रा बहुधा विनेदुः समागतास्तत्र तु नागयक्षा महर्षयश्चक्रचराश्च सिद्धाः नभः समावृत्य च पक्षिसङ्घा विनेदुरुच्चैः परमप्रहृष्टाः आयान्तं सरथं दृष्ट्वा तूर्णमिन्द्रजितं कपिः विननादमहानादं व्यवर्धत च वेगवान् इन्द्रजित्तु रथं दिव्यम् आस्थितश्चित्रकार्मुकः धनुर्विस्फारयामास ततिजूर्जितनिस्वनम् ततः समेतावति तीक्ष्णवेगौ महाबलौ तोरणनिर्विशङ्कौ कपिश्च रक्षोऽधिपतेश्च पुत्रः सुरासुरेन्द्राविव बद्धवैरौ स तस्य वीरस्य महारथस्य धनुष्मतः संयति सम्मतस्य शरप्रवेगं व्यहनत् प्रवृद्धः चचारमार्गे पितुरप्रमेयः ततः शरानायत तीक्ष्णशल्यान् सुपत्रिणः काञ्चन चित्रपुङ्खान् मुमोच वीरः परवीरहन्ता सुसम्नतान् वज्रनिपातवेगान् स तस्य तुस्यन्दन निस्वनं च मृदङ्गभेरीपटहस्वनं च विकृष्यमाणस्य च कार्मुकस्य निशम्य घोषं पुनरुत्पपात शरणामन्तरेष्वासु व्यवर्तत महाकपिः हरिस्तस्याभिलक्ष्यस्य मोहयल्लक्ष्यसंग्रहम् शरणामग्रतस्तस्य पुनः समभिवर्तत प्रसार्य हस्तौ हनुमान् उत्पपातानिलात्मजः तावुभौ वेगसम्पन्नौ रणकर्मविशारदौ सर्वभूतमनोग्राही चक्रतुर्युद्धमुत्तमम् हनूमतो वेदन राक्षसोऽन्तरम् न मारुतिस्तस्य महात्मनोऽन्तरम् परस्परम् निर्विषहौ बभूवतुः समेत्यतौ देव समानविक्रमौ ततस्तु लक्ष्ये स विहन्यमाने शरेष्वमोघेषु च सम्पतत्सु जगाम चिन्तां महतीं महात्मा समाधिसंयोगसमाहितात्मा ततो मतिं राक्षसराजसूनुः चकार तस्मिन् हरिवीर्यमुखे अवध्यतां तस्य कपेः समीक्ष्य कथं निगच्छेदिति निग्रहार्थम् ततः पैतामहं वीरः सोऽस्त्रमस्त्रविदाम्बरः सन्दधे सुमहातेजाः तं हरिप्रवरं प्रति अवध्योऽयमिति ज्ञात्वा तमस्त्रेणास्त्रतत्त्ववित् निजग्राह महाबाहुः मारुतात्मजमिन्द्रजित् तेन बद्धस्ततोऽस्त्रेण राक्षसेन स वानरः अभवन्निर्विचेष्टश्च पपात च महीतले ततोत बुद्ध्वा स तदस्त्रबन्धम् प्रभो प्रभावात् विगतात्मवेगः पितामहानुग्रहमात्मनश्च विचिन्तयामास हरिप्रवीरः ततः स्वायम्भुवैर्मन्त्रैः ब्रह्मास्त्रमभिमन्त्रितम् हनूमांश्चिन्तयामास वरदानं पितामहात् न मेऽस्य बन्धस्य च शक्तिरस्ति विमोक्षणे लोकगुरो प्रभावात् इत्येवमत्वा विहितोऽस्त्रबन्धो मयात्मयोनेरनुवर्तितव्यः स वीर्यमस्त्रस्य कपिर्विचार्य पितामहानुग्रहमात्मनश्च विमोक्षशक्तिं परिचिन्तयित्वा पितामहाज्ञाम् अनुवर्तते स्म अस्त्रेणापि हि बद्धस्य भयं मम न जायते पितामहमहेन्द्राभ्याम् रक्षितस्यानिलेन च ग्रहणे वापि रक्षोभिः महान्मे गुणदर्शनः राक्षसेन्द्रेण संवादः तस्मात् गृह्णन्तु मां परे
स निश्चितार्थः परिवीरहन्ता समीक्षकारी विनिवृत्तचेष्टः परैप्रसह्याभिगतैर्निगृह्य ननादतैस्तैः परिभत्स्यमानः ततः सम्राक्षसा दृष्ट्वा निर्विचेष्टमरिन्दमम् बबन्धुः क्षणवल्कैश्च द्रुमचीरैश्च संहतैः सरोचयामास परैश्च बन्धनम् प्रसह्य वीरैरभिनिग्रहम् च कौतूहलान् माम् यदि राक्षसेन्द्रो द्रष्टुम् व्यवस्येदिति निश्चितार्थः सबद्धस्तेन वल्केन विमुक्तोऽस्त्रेण वीर्यवान् अस्त्रबन्धः स चान्यम् हि न बन्धमनुवर्तते अथेन्द्रजित्तु द्रुमचीरबद्धम् विचार्य वीरः कपिसत्तमम् तत् विमुक्तमस्त्रेण जगाम चिन्ताम् नान्येन बद्धो ह्यनुवर्ततेऽस्त्रम् अहो महत्कर्म कृतम् निरर्थकम् न राक्षसैर्मन्त्रगतिर्विमृष्टा पुनश्च नास्त्रे विहतेऽस्त्रमन्यत् प्रवर्तते संशयिता स्म सर्वे अस्त्रेण हनुमान् मुक्तो नात्मानमवबुध्यत कृष्यमाणस्तु रक्षोभिः तैश्च बन्धैर्निपीडितः हन्यमानस्ततः क्रूरैर्राक्षसैः काष्ठमुष्टिभिः समीपम् राक्षसेन्द्रस्य प्राकृष्यत स वानरः अथेन्द्रजित्तम् प्रसमीक्ष्य मुक्तम् अस्त्रेण बद्धम् द्रुमचीरसूत्रैः व्यदर्शयत्तत्र महाबलन्तम् हरिप्रवीरम् सगणाय राज्ञे तम् मत्तमिव मातङ्गम् बद्धम् कपिवरोत्तमम् राक्षसा राक्षसेन्द्राय रावणाय न्यवेदयन् कोऽयम् कस्य कुतो वात्र किम् कार्यम् को व्यपाश्रयः इति राक्षसवीराणाम् तत्र संजज्ञिरे कथाः हन्यताम् दह्यताम् वापि भक्ष्यतामिति चापरे राक्षसास्तत्र संक्रुद्धाः परस्परमथा ब्रुवन् अतीत्यमार्गम् महसा महात्मा स तत्र रक्षोऽधिपपादमूले ददर्श राज्ञः परिचारवृद्धान् गृहम् महारत्नविभूषितम् च स ददर्श महातेजा रावणः कपिसत्तमम् रक्षोभिर्विकृताकारैः कृष्यमाणमितस्ततः राक्षसाधिपतिम् चापि ददर्श कपिसत्तमः तेजो बलसमायुक्तम् तपन्तमिव भास्करम् सरोषसंवर्तित ताम्रदृष्टिः दशाननस्तम् कपिमन्ववेक्ष्य अथोपविष्टान् कुलशीलवृद्धान् समादिशत्तम् प्रतिमन्त्रिमुख्यान् यथाक्रमम् तैः स कपिर्विपृष्टः कार्यार्थमर्थस्य च मूलमादौ निवेदयामास हरीश्वरस्य दूतशकाशादहमागतोऽस्मि इत्यार्षे श्रीमद् रामायणे वाल्मीकीये आदिकाव्ये चतुर्विंशतिसहस्रिकायाम् संहितायाम् सुन्दरकाण्डे इन्द्रजित् अभियोगो नाम 48 सर्गः।